शनिदेव को न्याय का देवता कहा जाता है और शनिदेव को प्रसन्न करना बहुत ही मुश्किल होता है। जब शनिदेव खुश होते हैं तो अपार धन और ऐश्वर्य प्रदान करते हैं। इस मंत्र को कम से कम 108 बार जाप करना चाहिए और सुनने मात्र से भी शनिदेव खुश होते हैं। इस मंत्र का जप ग्रह शांति के लिए किया जाता है, जिसका अर्थ है जिन देवता की काया नीले रंग की है, जो सूर्य देव और छाया की संतान हैं, जिन्हें यम के बड़े भाई के रूप में जाना जाता है, मैं ऐसे शनिदेव को कोटि कोटि प्रणाम करता हूं। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः नमामि शनिश्चराम्। ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं
छायामृत्तडं सम्भूतः नमामि शनैश्चराम् ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृत्तडं सम्भूतः नमामि शनैश्चराम् ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृत्तडं सम्भूतः नमामि शनैश्चराम् ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृत्तडं सम्भूतः नमामि शनैश्चराम् ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृत्तडं सम्भूतः नमामि शनैश्चराम् ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृत्तडं सम्भूतः नमामि शनैश्चराम् ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृत्तडं सम्भूतः नमामि शनैश्चराम् ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृत्तडं सम्भूतः नमामि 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 ॐ
ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृत्तडं सम्भूतः नमः। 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 ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृत्तडं सम्भूतः नमः।
ॐ नीलाञ्जनाय समाभासः रविपुत्रः यमाग्रजं छायामृतडं सम्भूतः